इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य नवदिल्ल्यां राष्ट्रपतिभवने समनुष्ठिते समारोहे ऐषमो राष्ट्रिय विज्ञान पुरस्कारान् व्यतरत्। निर्वाचनायोगेन विशेष गहन पुनरीक्षण अभियानस्यानन्तरं मध्यप्रदेशस्य कृते मतदातृसूच्याः प्रारूपं प्रकाशितम्। केरलस्य छत्तीसगढस्य अण्डमान निकोबार द्वीप समूहस्य च प्रारूप मतदातृसूची अनन्तरं प्रख्यापयिष्यते। भारतं चक्रवातेन प्रभाविताय श्रीलंकादेशाय पुनर्निर्माणार्थं $450 मिलियन मूल्यात्मकं सहायता पुटकं प्रदास्यति। अन्ताराष्ट्रिय नागरिक विमानन संघटन परिषदि भारतं सर्वाधिकैः मतैः पुनश्चितम्। नवदिल्लीस्थस्य बांग्लादेश उच्चायोगस्य बहिः भूरि संघटनैः अल्पसंख्यकेषु अत्याचार विषये तथा सम्मर्दद्वारा दीपूचन्द्रदासस्य हत्यायाः विरोधे प्रदर्शनम् आचरितम्। अपि च महिला क्रिकेट क्रीडायां भारतम् अद्य सायं विशाखापट्टनम क्रीडाङ्गणे द्वितीये 20-20 स्पर्धाद्वन्द्वे श्रीलंका देशं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। राष्ट्रपतिः द्रौपदी मुर्मू अद्य नवदिल्ल्यां राष्ट्रपतिभवने समनुष्ठिते समारोहे ऐषमो राष्ट्रिय विज्ञान पुरस्कारान् व्यतरत्। एषः पुरस्कारः विज्ञाने प्रौद्योगिक्यां नवाचार क्षेत्रे च असाधारण योगदानार्थं देशस्य सर्वोच्च सम्मानः मन्यते। एतस्मिन् वर्षे एते पुरस्काराः श्रेणी चतुष्टये प्रदत्ताः सन्ति। तद्यथा विज्ञानरत्नं, विज्ञानश्री, विज्ञान युव शान्ति स्वरूप भटनागरः, विज्ञानदल पुरस्कारश्चेति। प्रख्यात खगोल वैज्ञानिकः पद्मविभूषणेन सम्मानितः प्रोफेसर जयन्त विष्णु नार्लिकरः मरणात् परं विज्ञानरत्न पुरस्कारेण सम्मानितः। एतदतिरिच्य 8 वैज्ञानिकाः विज्ञानश्रीः इति सम्मानेन सम्मानिताः सन्ति। 14 युववैज्ञानिकाश्च विज्ञान युवा पुरस्कार भाजनीभूताः। अथ च CSIR इति दलस्य अरोमा अभियानं विज्ञानदल पुरस्कारेण पुरस्कृतम्। राष्ट्रपतिः प्रावोचत् यत् एतादृशाः पुरस्काराः देशे वैज्ञानिक चिन्तनस्य, नवाचारस्य च प्रेरणाप्रदाने आवश्यकाः सन्ति। राष्ट्रपतिः द्रौपदी मुर्मू वर्या इंटेलिजेंस ब्यूरो इति 4 संस्थायाः भूमिकां प्राशंसत्। नवदिल्ल्याम् आयोजिते 38 इंटेलिजेंस ब्यूरो इति 4 विभागस्य शताब्दी अक्षयनिधि व्याख्यानसत्रे उपस्थितान् जनान् सम्बोधयन्ती राष्ट्रपतिः द्रौपदी मुर्मू वर्या प्रत्यपादयत् यत् इंटेलिजेंस ब्यूरो इति 4भिकरणेन राष्ट्रिय सुरक्षायाः निश्चप्रचं प्रबन्धने, भारतस्य एकतायाः अखण्डतायाश्च रक्षणे अत्यन्तमेव महत्वपूर्णा भूमिका निर्व्यूढास्ति। अमुना प्रोदितं यत् विगते दशके IB इति 4भिकरण सदृशैः अभिकरणैः अनेकानि आन्तरिक संकटानि निष्क्रीकृतानि सन्ति। राष्ट्रपतिना 4भिकरण विभागः देशस्य अदृश्य नायकत्वेन प्रतिपाद्य तस्य समर्पणस्य, सेवाभावस्य च प्रशंसापि विहिता। एतद्वक्तव्यं राष्ट्रिय सुरक्षायां गुप्तचर संस्थानां मौनं सशक्तं च योगदानं स्पष्टतया रेखाङ्कयति। शृण्वन्तु तावत् किं ब्रूते राष्ट्रपतिः। Internal security has enabled our people and the nation to march ahead with greater energy and speed on several paths of growth and development. As a result, India has emerged as one of the fastest growing major economies and is poised to become the 3rd largest economy in the near future. निर्वाचनायोगेन विशेष गहन पुनरीक्षण अभियानस्य अन्तर्गतं मध्यप्रदेशस्य कृते प्रारूप मतदातृसूची प्रख्यापिता। आपत्तयः जनवरी 22 यावत् अभियाचिताः सन्ति। ध्येयमस्ति यत् निर्वाचनायोगेन सार्धैकमासपर्यन्तं गृहे गृहे विशेष गहन पुनरीक्षण अभियानस्यानन्तरम् अद्य मध्यप्रदेशस्य प्रारूप मतदातृसूची प्रख्यापिता अस्ति। एषा सूची राज्यस्य सर्वेभ्यः 3,200 मितेभ्यः विधानसभा आसनेभ्यः प्रकाशिता अस्ति। सर्वेषु मतदानकेन्द्रेषु च उपलब्धास्ति। अस्यां प्रक्रियायां मृतकानां, स्थानान्तरितानाम्, अनुपस्थितानां
मुधा मतदातॄणां जनानां च नामानि अपाकृतानि सन्ति। येषां विद्यमानानां मतदातॄणां नामानि सूच्यां नैव समाविष्टानि ते आवश्यक प्रपत्रकैः साकं जनवरी 22 यावत् आपत्तिं पञ्जीकर्तुम् अर्हन्ति। अन्तिम मतदातृ सूची आगामि वर्षस्य फरवरी 21 यावत् प्रख्यापयिष्यते। युगपदेव केरलस्य, छत्तीसगढस्य, अण्डमान निकोबारस्य च प्रारूपसूचिकाः अपि अद्यैव अनन्तरं प्रख्यापयिष्यन्ते। पश्चिमबंगाले निर्वाचनायोगेन विशेष गहन पुनरीक्षण अभियानस्य अनन्तरम् अपञ्जीकृत मतदातॄणां वादश्रवणस्य प्रथमः चरणः शनिवासरात् प्रभृति आरप्स्यते। एतदन्तर्गतं प्रायः 32 लक्षमिताः जनाः समावेक्ष्यन्ते। एतस्मिन् चरणे प्रायः 32 लक्षमिताः तादृशाः मतदाताराः समाविष्टाः भविष्यन्ति येषां नामानि 2000-तमवर्षस्य मतदातृसूच्यां नैव समाविष्टानि आसन्। मुख्य निर्वाचनाधिकारी कार्यालयस्य अनुसारेण अस्मिन् सन्दर्भे अधुना यावत् 10 लक्षमितेभ्यः मतदातृभ्यः सूचनाः प्रेषिताः सन्ति। तत्रैव 20 लक्षमिताः अतिरिक्ताः सूचनाः अद्य प्रभृति प्रेष्यन्ते। गणनाचरणस्य अवसरे समस्ते राज्ये आहत्य 68,031 लक्षमिताः अपञ्जीकृताः मतदाताराः चिह्नीकृताः सन्ति। एतस्याः प्रक्रियायाः उद्देश्यः योग्य मतदातृजनानां सूच्यां समावेशः वर्तते। सहैव निर्वाचन प्रक्रियायाम् अधिक पारदर्शितायाः प्रवर्तनं वर्तते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले अथ च न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतं श्रीलङ्कादेशस्य कृते $450 मिलियन मूल्यात्मकं सहायतापुटकं चक्रवात प्रभावित क्षेत्राणां पुनर्निर्माण हेतुः प्रदास्यति। डिटवाह इत्याख्येन चक्रवातेन प्रभावित श्रीलङ्कायाः सहयोगार्थं भारतेन एषा पुनर्निर्माण सहयोग घोषणा कृतास्ति। कोलम्बो नगरे सञ्चारमाध्यमानि सम्बोधयन् विदेशमन्त्री डॉ एस जयशंकरः प्रत्यपादयत् यत् एतस्मिन् साहाय्यपुटके $300 मिलियन मूल्यात्मिका शैथिल्यीकृता ऋण सहायता अस्ति चेत् $100 मिलियन मूल्यात्मकः अनुदान राशिः वर्तते। डॉ जयशंकरः न्यगदत् यत् भारतं संकटकाले श्रीलङ्कादेशेन साकं सुदृढतया तिष्ठति, तस्य पुनर्निर्माणे च पूर्ण सहयोगम् आचरिष्यति। नागरिक विमानन मन्त्रिणा श्रीराममोहन नायडुना प्रोक्तं यत् अन्ताराष्ट्रिय नागरिक विमानन संघटनस्य परिषदि भारतं सर्वाधिकैः मतैः पुनश्चितम्। सामाजिक सञ्जालीय तन्त्रे मन्त्रिणा व्यलेखि यत् प्रधानमन्त्रिणः श्री नरेन्द्रमोदिनः नेतृत्वे भारतीय विमानयान क्षेत्रस्य महती प्रसिद्धि सम्पूर्णे विश्वे जाजायते। श्री नायडुः अवदत् यत् सः अद्य अन्ताराष्ट्रिय नागरिक विमानन संघटनस्य नो कंट्री लेफ्ट बिहाइंड इनिशिएटिव इत्यस्मिन् प्रकल्पे भारतस्य समर्थनं समीक्षितवान्। अपि च तत्र भारतं महत्वपूर्ण सहभागिरूपेण उपस्थाय विकासशील देशेभ्यः साहाय्यं प्रददाति। सहैव अन्ताराष्ट्रिय नागरिक विमानयान संघटनस्य मानकानाम् अनुशंसितम् अभ्यासं च प्रोत्साहयति। विश्व हिन्दू परिषद, बजरंग दलं चेत्यादयः अनेकाः संस्थाः अद्य नवदिल्ल्यां बांग्लादेश उच्चायोगस्य बहिः बांग्लादेशे अल्पसंख्यक हिन्दूनाम् उपरि दुरापन्नानाम् अत्याचाराणां दीपुचन्द्रदासस्य हत्यायाश्च विरोध प्रदर्शनम् आचरितवन्तः। उच्चायोगस्य बहिः सुरक्षा व्यवस्था वर्धिता अस्ति। तथा च क्षेत्रम् आरक्षकाणाम् अर्धसैनिक बलानां च नियुक्त्या सह त्रिस्तरीय अवरोधेन सुरक्षीकृतमस्ति। एतदतिरिच्य विदेश मन्त्रालयः अवदत् यत् भारतं बांग्लादेशस्य परिवर्तितां परिस्थितिं निशितदृष्ट्या निरीक्षते। भारतीय उच्चायोगस्य अधिकारिणः बांग्लादेशस्य अधिकारिभिः सह सम्पर्के सन्ति। अल्पसंख्यकानाम् उपरि आक्रमणानां विषये गम्भीरां चिन्तां च प्रकटयन्ति। भारतस्य उपराष्ट्रपतिः श्री CP राधाकृष्णन् इत्यसौ अद्य पूर्व प्रधानमन्त्रिणः चौधरी चरणसिंह जयन्त्यवसरे चौधरी चरणसिंह तस्मै श्रद्धाञ्जलिं समर्पितवान्। सामाजिक सञ्जालीय तन्त्रे श्री राधाकृष्णन् वर्यः अवदत् यत् पूर्व प्रधानमन्त्री महान् नेता आसीत्, कृषिकल्याणस्य प्रबलः समर्थकः आसीत्।
अपि च क्रिकेट क्रीडायां महिला क्रिकेट क्रीडायां भारतम् अद्य सायं विशाखापत्तनम क्रीडाङ्गणे द्वितीये 20-20 स्पर्धाद्वन्द्वे श्रीलंका देशं सम्मुखीकरिष्यति। ध्यानास्पदमस्ति यत् श्रृंखलायां भारतीयं दलं वर्तमाने 0-1 अङ्केन अग्रे वर्तते इति वार्ताः।